सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। अस्यां सभायां उपस्थिताः सर्वे विद्वांसः सर्वान् प्रणिपत्य अद्य अहं भवतां सर्वेषाम् अग्रे न्यायसिद्धान्तमुक्तावलीग्रन्थमाश्रित्य यथामति आकाशात्मनो साधर्म्यं प्रतिपादयामि। तत्र प्रथमं तावत् साधर्म्यं नाम किमिति केवलं समानो धर्मो येषान्ते इति सधर्मः एवं सधर्माणां भावः साधर्म्यं। तत्र समानो धर्मो येषान्ते इत्युक्ते समानधर्मवन्तः इति ज्ञायते एवं समानधर्मवतां भावः समानधर्मवत्वं मतवन्तात् विहितः भावप्रत्ययः प्रकृत्यर्थं गमयति इति ज्ञानात् मतवन्तात् विहितः भावप्रत्ययः प्रकृत्यर्थं गमयति इति ज्ञानात् समानधर्मवत्वम् इत्यस्य अर्थः भवति समानधर्मः। तर्हि आकाशात्मनो समानो धर्मः कः इति जिज्ञासा। तदा ग्रन्थकारो भवति अव्याप्यवृत्ति क्षणिको विशेषगुणैश्वर्ये इति कारिकामाध्यमेन ग्रन्थकारेण आकाशात्मनोः द्वे साधर्म्ये प्रतिपादिते। तत्र प्रथमं साधर्म्यमस्ति अव्याप्यवृत्ति विशेषगुणवत्वम् इति। तत्र प्रथमं तावत् अव्याप्यवृत्तित्वम् इति कियं भवति। तत्र न व्याप्य वर्तते इति अव्याप्यवृत्तिः। यथा गंगायां नौका वर्तते, सा नौका गंगाम् अभिव्याप्य न वर्तते, अतः नौका अव्याप्यवृत्तिः अस्ति। तथा लक्षणं वर्तते अव्याप्यवृत्तेः स्वभावसमानाधिकरण्यं। यथा स्वं नौका स्वभावः नौकाभावः तस्य समानाधिकरणं नौकायाम् अस्ति। इदं कथं वक्तव्यं यथा दीधिकारेण किमुक्तमस्ति संयोगस्य नाम संयोगेन धूमः अव्याप्यवृत्तिः नास्ति परं धूमसंयोगः अव्याप्यवृत्तिः अस्ति इति चिन्तितमस्ति। अन्यथा पर्वतोनिमादित्यस्य सदेतुत्वमेव न स्यात्, धूमस्य सदेतुत्वं न स्यात्। यतोहि तत्रैव मूलावचनं तत्र इहनितं पर्वते उदासवनशिखरे इति द्वितीयवचनमस्ति। अर्थात् पर्वतेपि नितम्बावच्छेदेन बन्धे अस्ति चेदपि शिखरावच्छेदेन नास्ति, व्याप्यवृत्तिः न भवति। अतः तत् दीधिकारसम्मतं तदस्ति। परन्तु तन्मतं विहाय संयोगः नाम धूमसंयोगः अव्याप्यवृत्तिर् भवति, परन्तु धूमः अव्याप्यवृत्तिर्नास्ति इति मन्तव्यमस्ति। नौकापि व्याप्यवृत्तिरेव इति वा? तत्र इति अन्यथा पर्वतोनिमादित्यस्य कार्यते, परन्तु दीधिकारेण समर्थितमस्ति, दुष्टं नास्ति परन्तु पृथक्तया कार्यते। नौकासंयोगः अव्याप्यवृत्तिः, नौका तु व्याप्यवृत्तिनी। तत्र लक्षणं जातं तत्र आकाशात्मनसाधर्म्यस्य अव्याप्यवृत्तिविशेषगुणवत्वम् इति। अव्याप्यवृत्तिरिव विशेषगुणः तद्वत्त्वं यत्र तदेव आकाशात्मनसाधर्म्यं। तत्र अव्याप्यवृत्तिविशेषगुणः अस्ति शब्दः ज्ञानं। यथा यस्मिन् देशे सप्त उत्पद्यते तं देशं विहाय अन्यत्र सप्तभावः अस्ति एवं तत्र यस्मिन् शरीरावच्छेदे तत्र ज्ञानमुत्पद्यते, वच्छिन्ने शरीरज्ञानमुत्पद्यते तं विहाय अन्यत्र ज्ञानभावः अस्ति। अतः अव्याप्यवृत्तिविशेषगुणः शब्दः ज्ञानं तद्वत्त्वं शब्दवत्त्वम् आकाशे एवं ज्ञानवत्त्वम् आत्मनि इति कृत्वा आकाशात्मनो साधर्म्यं भवत्येव। एवं अत्र पदकृत्यं विधीयते। तत्र अव्याप्यवृत्तिविशेषगुणवत्वम् तत्र विशेषपदम् उच्यते, तदा लक्षणं भवति अव्याप्यवृत्तिगुणवत्वम् इति। तदा अव्याप्यवृत्तिगुणवत्वं क्षणिकगुणवत्वं गुणवत्वं क्षणिकविशेषगुणवत्वं पश्चात् पृथक् तत्र विशेषपदं उच्यते चेत् लक्षणं भवति अव्याप्यवृत्तिगुणवत्वम् इति। तत्र अव्याप्यवृत्तिगुणः संयोगः तद्वत्त्वं पृथिव्यादौ कृत्वा पृथिव्यादिस्य अतिव्याप्तिः भवति। तत्र अतिव्याप्तिवारणाय विशेषपदं देयं। तत्ते च विशेषपदे संयोगे विशेषगुणत्वाभावात् पृथिव्यादौ अतिव्याप्तिर्न भवति। एवं अत्र अव्याप्यवृत्तिविशेषगुणवत्वम् इत्यत्र अकारः नोच्यते। न यदि नोच्यते चेत् लक्षणं भवति व्याप्यवृत्तिविशेषगुणवत्वम् इति। व्याप्यवृत्तिविशेषगुणः रूपं तद्वत्त्वं पृथिव्यादौ इति कृत्वा पृथिव्यादौ अतिव्याप्तिः भवितुं शक्नुयात्। अतः तत्र नयः अपि कर्तव्यः, अकारः अपि देयः। तथा च लक्षणं भवति अव्याप्यवृत्तिविशेषगुणवत्वम् इति लक्षणं भवति।
एवं द्वितीयं लक्षणं द्वितीयं साधारणम् अस्ति क्षणिकविशेषगुणवत्वमिति। अत्र क्षणिकत्वं नाम किम् इति ग्रन्थकारः वदति। तृतीयक्षणवृत्तिध्वंसप्रतियोगित्वं क्षणिकत्वं। यथा प्रथमक्षणे शब्दः उत्पद्यते, द्वितीयक्षणे शब्दस्य स्थितिः भवति, तृतीयक्षणे शब्दो विनश्यति। एवं ज्ञानमपि प्रथमक्षणे उत्पद्यते, द्वितीयक्षणे ज्ञानस्य स्थितिः भवति, तृतीयक्षणे ज्ञानस्य नाशो भवति। योग्यविशेषगुणानां स्वतन्त्रविशेषगुणनाशत्व नियमः। अतः तृतीयक्षणवृत्तिध्वंसः ज्ञानध्वंसः शब्दध्वंसः तस्य प्रतियोगित्वं ज्ञाने शब्दे एवं क्षणिकविशेषगुणः शब्दः ज्ञानं तद्वत्त्वम् आकाशे ज्ञानवत्त्वम् आकाशे शब्दवत्त्वम् आत्मनि ज्ञानवत्त्वम् आत्मनि शब्दवत्त्वम् आकाशे इति कृत्वा लक्षणसम्बन्धः भवति। परन्तु अत्र कश्चित् पृच्छ्यते कदाचित् रूपमपि तृतीयक्षणे विनश्येत् तदा तृतीयक्षणवृत्तिध्वंसप्रतियोगित्वं कदा इत्यस्य भवतः कदा नश्यति? तृतीयक्षणे कदा नश्यति? उत्पन्नविनश्यस्य अन्यत्र पाति अन्यत्र कापि रूपं नश्यति वा? पाकस्थले नश्यति वा? तृतीयक्षणे पाकस्थले कति क्षणे नश्यति पाकः? प्रथमक्षणे स्यात्। तत्र यद्रूपं तृतीयक्षणे विनश्यति तदपि तद्रूपं क्षणिकविशेषगुणः अस्ति। तद्वक्तुं पृथिव्यामिति कृत्वा आकाशात्मनो आश्रयनाशात् तृतीयक्षणे आश्रयनाशात् यत्र नष्टः तादृशस्तरे एव वर्तते। तत्र पृथिव्यादिषु अतिव्याप्तिः भवति। तत्र अतिव्याप्तिवारणाय ग्रन्थकारेण परिष्कृतं तत्र क्षणिकत्वम् इत्यस्य अर्थो भवति चतुक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्वमिति ग्रन्थकारेण प्रतिपादितम्। अर्थात् चतुक्षणवृत्तीया जन्य तत्र वृत्तीया जाति तादृशजातिमान् यो विशेषगुणः तद्वत्त्वं यत्र तदेव आकाशात्मनो साधर्म्यम्। तत्र यद्रूपं तृतीयक्षणे विनश्येत् तद्रूपं चतुक्षणवृत्तिजन्यं नास्ति। अतः चतुक्षणवृत्तिजन्यं साधारणं रूपं गृह्यते। तत्र वृत्तिजातिः रूपत्वजातिः, तत्र अवृत्तिजातिः शब्दत्वजातिः ज्ञानत्वजातिः, तादृशजातिमान् विशेषगुणः शब्दः ज्ञानं तद्वत्त्वं शब्दवत्त्वम् आकाशे ज्ञानवत्त्वम् आत्मनि इत्युक्त्वा आकाशात्मनो साधर्म्यं भवति। तत्र अत्र एका जिज्ञासा आगच्छति अत्र भवद्भिः चतुक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्वमिति लक्षणं किमर्थं प्रतिपादितं? तत्र तृतीयक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्वमिति लक्षणे कृते सत्यपि तद्दोषो तद् लक्षणं तु भवत्येव। तदा उच्यते यदि तृतीयक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्वमित्येव लक्षणं क्रियते चेत् तत्र आत्मनि अव्याप्तिर्भवति। कथं? तत्र यथा बुद्धिः सामान्यबुद्धिः द्वितीयक्षणे तिष्ठति तृतीयक्षणे नश्यति, एका अपेक्षा बुद्धिः अस्ति, सा अपेक्षा बुद्धिः तृतीयक्षणपर्यन्तं तिष्ठति। अतः ज्ञानमित्येव बुद्धिः तृतीयक्षणे नश्यति। तत्र सामान्यबुद्धिः तृतीयक्षणे नश्यति वा तद् बुद्धिरेव एकमेव परन्तु बुद्धिः तृतीयक्षणे नश्यति इति सर्वेषां ज्ञानमुच्यते चेत् सम्यक् स्फीयते। सर्वेषां बुद्धिः तृतीयक्षणे नश्यति। तत्र ज्ञानं बुद्धिपर्यायः समानमेव परन्तु तथा ध्वन्यते। तत्र उच्यते सिद्धान्तः तत्र ज्ञानं तृतीयक्षणे प्रथमक्षणे उत्पद्यते, द्वितीयक्षणे तस्य स्थितिः भवति, तृतीयक्षणे नाशो भवति। एवं तत्र अपेक्षावृत्तिः तृतीयक्षणपर्यन्तं तिष्ठति एव। तथा च तृतीयक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्वमिति लक्षणं क्रियते चेत् तृतीयक्षणवृत्तिजन्या अपेक्षावृत्तिः तत्र वृत्तिजातिः ज्ञानत्वजातिः अवृत्तिजातिः शब्दत्वजातिः तादृशजातिमान् विशेषगुणः शब्दः तद्वत्त्वम् आकाशे इति कृत्वा आकाशस्य साधर्म्यं तु भवत्येव परन्तु आत्मनो साधर्म्यं न भवति। अतः चतुक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्वमित्येव वक्तव्यं। तत्र लक्षणं भवति चतुक्षणवृत्तिजन्यावृत्तिजातिमद् आकाशस्य साधर्म्यं भवति इत्युक्तं भवति। केन सह भवति? आकाशस्तु एक एव। तत्र लक्षणं न गच्छति।
भवतः साधर्म्यम् उच्यते चेत् केन सह साधर्म्यं वर्तते आकाशस्य लक्षणं गच्छति इति अतएव उभयोः आकाशात्मनोः उभयोर्न भवति एवं तत्र तदानीं साधर्म्यं नायाति एवं एकत्र लक्षणसङ्गमने एव साधर्म्यम् एकत्र लक्षणं गच्छति अन्यत्र न गच्छति साधर्म्यम् एवं तत्र लक्षणे चतुक्षणवृत्तिजन्या वृत्तिजाति तर्हि क्षणिकत्वमात्रं गच्छति हा भवतः क्षणिकत्वं परिस्थितमस्ति चतुक्षणवृत्तिजन्या वृत्तिजातिमत् विशेषगुणवत्वम् इत्यत्र जन्यपदम् उच्यते चेत् लक्षणं भवति चतुक्षणवृत्तिजातिमत् विशेषगुणवत्वम् इति तत्र चतुक्षणवृत्ति तत्र जन्यं नास्ति चतुक्षणवृत्ति ईश्वरज्ञानस्य नित्यत्वात् चतुक्षणवृत्तित्वमस्त्येव चतुक्षणवृत्ति ईश्वरज्ञानं तत्र वृत्तिजातिः ज्ञानत्वजातिः अवृत्तिजातिः शब्दत्वजातिः तादृशजातिमान् विशेषगुणः शब्द तद्वत्त्वम् आकाशे इति कृत्वा तत्र उभयोः साधर्म्यं भवितुं न शक्नोति अतः जन्यमिति पदं दीयं तद्धितजन्य इति पदे चतुक्षणवृत्तिजन्यपदेन तत्र ईश्वरज्ञानं कर्तुं न शक्यते ईश्वरज्ञानस्य नित्यत्वात् अतः चतुक्षणवृत्तिजन्यावृत्तिजातिमत् विशेषगुणवत्वम् इति लक्षणे प्रवेशति तत्र ईश्वरज्ञानमादाय तत्र आत्मनि अव्याप्ति अथवा साधर्म्यस्य अवगमनं न भवति अतः लक्षणं भवति चतुक्षणवृत्तिजन्यावृत्तिजातिमत् विशेषगुणवत्वम् इति अत्र यदि जन्यपदम् उच्यते तदापि तत्र द्विषत्वादिकम् आदाय आकाशजीवात्मनः साधर्म्यं तु भवति यथा चतुक्षणवृत्त्यवृत्तिजातिमत् विशेषगुणवत्वम् इति चतुक्षणवृत्ति ईश्वरज्ञानं तत्र वृत्तिजातिः द्वेषत्वजातिः शब्दत्वजातिः तादृशजातिमान् विशेषगुणः द्वेषः शब्दः द्वेषवत्वं जीवात्मनि एवं शब्दवत्वम् आकाशे इति कृत्वा आकाशजीवात्मनः साधर्म्यं भवति एवं अत्र विशेषपदं किमर्थं दत्तम् इति प्रश्नः अत्र विशेषपदम् उच्यते चेत् लक्षणं भवति चतुक्षणवृत्तिजन्यावृत्तिजातिवत् गुणवत्वम् इति अत्र केवलं चतुक्षणवृत्तिजन्यावृत्तिजातिवत् गुणवत्वम् इत्येव लक्षणं क्रियते चेत् तदा पृथिव्यादिषु काले अतिव्याप्तिर्भवति तत्र चतुक्षणवृत्तिजन्यं रूपं तत्र वृत्तिजातिः तत्त्वजातिः तत्र अवृत्तिजातिः परममहत्त्वजातिः एवं द्वित्वत्वजातिः तत्र तादृशजातिमान् गुणः परममहत्त्वत्वम् एवं द्वित्वसंख्या तद्वत्त्वं परममहत्त्वत्वं काले एवं द्वित्वत्वं पृथिव्यादिषु काले अतिव्याप्तिर्भवति तत्र अतिव्याप्तिवारणाय विशेषपदं दीयं तत्र च विशेषपदे परममहत्त्वत्वं एवं द्वित्वं ग्रहीतुं न शक्यते तस्य सामान्यगुणत्वात् कालस्तु एक एव अस्ति किल उपाधिः विद्यते परन्तु कालः वस्तुतः एक एव महाकालः तर्हि तत्र द्वित्वं संख्याकं भवति द्वित्वमादाय पृथिव्यां जले व्याप्ति काले द्वित्वं नास्ति एवं कथं चिन्तयितुं शक्यते वा तर्हि दोषः तु भवति वा ज्ञायते चेत् कथं शक्यते इति प्रश्नः विद्यतेव तत्र काले द्वित्वम् उपाधिमानाय द्रव्याणि कति सन्ति द्रव्याणि नव सन्ति नवत्वसंख्या अस्ति काले अस्ति न अपेक्षाकृतिमादाय आम् एवं तत्र विशेषपदं दीयते चेत् परममहत्त्वजातिमानाय द्वित्वजातिमानाय तत्र पृथिव्याम् एवं काले अतिव्याप्तिः दातुं न शक्यते तथा च लक्षणं भवति चतुक्षणवृत्तिजन्यावृत्तिजातिं विशेषगुणवत्वं यथावता आकाशात्मनो द्वे साधर्म्ये भवतः प्रथमं साधर्म्यं जातम् अव्याप्यवृत्तिविशेषगुणवत्वम् एवं द्वितीयं साधर्म्यं जातं चतुक्षणवृत्तिजन्यावृत्तिजातिं विशेषगुणवत्वम् इत्येव वक्तव्यं सुवचांसि इह प्रेम्यन्ते च संस्कृते